अथ 22 सर्गः। वीक्षमाणस्तु मन्दासुः सर्वतो मन्दमुच्छ्वसन् आदावेव तु सुग्रीवम् ददर्शानुजमग्रतः तम् प्राप्त विजयम् वाली सुग्रीवम् प्लवगेश्वरम् आभाष्य व्यक्तया वाचा सस्नेहमिदमब्रवीत् सुग्रीवदोषेण ममाम् गन्तुमर्हसि किल्बिषात् कृष्यमाणम् भविष्येण बुद्धिमोहेन माम् बलात् युगपद्विहितम् तात न मन्ये सुखमावयोः सौहार्दम् भ्रातृयुक्तम् हि तदिदम् जातमन्यथा प्रतिपद्यत्वमद्यैव राज्यमेषाम् वनौकसाम् मामप्यद्यैव गच्छन्तम् विद्धि वैवस्वतक्षयम् जीवितम् च हि राज्यम् च श्रियम् च विपुलाम् तथा प्रजहाम्येष वैतूर्णमहम् चागर्हितम् यशः अस्याम् त्वहमवस्थायाम् वीरवक्ष्यामि यद्वचः यद्यप्यसुकरम् राजन् कर्तुमेव त्वमर्हसि सुखार्हम् सुखसमृद्धम् बालमेनमबालिशम् बाष्पपूर्णमुखम् पश्य भूमौ पतितमङ्गदम् मम प्राणैः प्रियतरम् पुत्रम् पुत्रमिवौरसम् मया हीनमहीनार्थम् सर्वतः परिपालय त्वमप्यस्य पिता दाता परित्राता च सर्वशः भयेष्वभयदश्चैव यथाहम् प्लवगेश्वर एष तारात्मजः श्रीमांस्त्वया तुल्यपराक्रमः रक्षसाम् च वधे तेषामग्रतस्ते भविष्यति अनुरूपाणि कर्माणि विक्रम्य बलवान् रणे करिष्यत्येष तारेयस्तेजस्वी तरुणोऽङ्गदः सुषेण दुहिता चेयमर्थसूक्ष्मविनिश्चये औत्पातिके च विविधे सर्वतः परिनिष्ठिता यदेषा साध्विति ब्रूयात् कार्यम् तन्मुक्तसंशयम् न हि तारामतम् किञ्चिदन्यथा परिवर्तते राघवस्य च ते कार्यम् कर्तव्यमविशङ्कया स्यादधर्मो ह्यकरणे त्वाम् च हिंस्यादमानितः इमाम् च मालामाधत्स्व दिव्याम् सुग्रीवकाञ्चनीम् उदारा श्रीस्थिता ह्यस्याम् सम्प्रजह्यान्मृते मयि इत्येवमुक्तः सुग्रीवो वालिना भ्रातृसौहृदात् हर्षम् त्यक्त्वा पुनर्दीनो ग्रहग्रस्त इवोडुराट् तद्वालिवचनाच्छान्तः कुर्वन्युक्तमतन्द्रितः जग्राहसोऽभ्यनुज्ञातो मालाम् ताम् चैव काञ्चनीम् ताम् मालाम् काञ्चनीम् दत्त्वा दृष्ट्वा चैवात्मजम् स्थितम् संसिद्धः प्रेत्य भावाय स्नेहादङ्गदमब्रवीत् देशकालौ भजस्वाद्य क्षममाणः प्रिया प्रिये सुखदुःखसः काले सुग्रीववशगो भव यथा हि त्वम् महाबाहो लालितः सततम् मया न तथा वर्तमानम् त्वाम् सुग्रीवो बहुमन्यते नास्यामित्रैर्गतम् गच्छेर्मा शत्रुभिररिन्दम भर्तुरर्थपरोदाम् तः सुग्रीववशगो भव न चातिप्रणयः कार्यः कर्तव्यो प्रणयश्च ते उभयम् हि महादोषम् तस्मादन्तरदृग्भव इत्युक्त्वाथ विवृत्ताक्षः शरसम्पीडितो भृशम् विवृतैर्दशनैर्भीमैर्बभूवोत्क्रान्तजीवितः ततो विचुक्रुशस्तत्र वानराहतयूथपाः परिदेवयमानास्ते सर्वे प्रवगसत्तमाः किष्किन्धा ह्यद्यशून्या च स्वर्गते वानरेश्वरे उद्यानानि च शून्यानि पर्वताः काननानि च हते प्लवगशार्दूले निष्प्रभावानराः कृताः यस्य वेगेन महता काननानि वनानि च पुष्पौघेणानुबध्यन्ते करिष्यति तदद्यकः येन दत्तम् महद्युद्धम् गन्धर्वस्य महात्मनः गोलभस्य महाबाहोर्दश वर्षाणि 5 च नैव रात्रौ न दिवसे तद्युद्धमुपशाम्यति ततः 16मे वर्षे गोलभो विनिपातितः तम् हत्वा दुर्विनीतम् तु वालीदंष्ट्राकरालवान्
सर्वा भयङ्करोऽस्माकम् कथमेष निपातितः हते तु वीरे प्लवगाधिपे तदा प्लवङ्गमास्तत्र न शर्मलेभिरे वने चराः सिंहयुते महावने यथा हि गावो निहते गवाम् पतौ ततस्तु तारा व्यसनार्णवप्लुतामृतस्य भर्तुर्वदनम् समीक्ष्य सा जगाम भूमिम् परिरभ्य वालिनम् महाद्रुमम् छिन्नमिवाश्रिता लता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 22 सर्गः।